शीर्ष्टिं गृध्रशीर्ष्टिं च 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 अपेतो निर्वृतिगुं हथः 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 परिबाधग्स्तेत कुक्षम् परिबाधग्स्तेत कुक्षम् परिबाधग्स्तेत कुक्षम् परिबाधग्स्तेत कुक्षम् परिबाधग्स्तेत कुक्षम् निजङ्घगुंसबलोदरम् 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 सतानुभात्स्याजयासः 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 अग्नेनाशय सन्दृशः अग्नेनाशय सन्दृशः अग्नेनाशय सन्दृशः अग्नेनाशय सन्दृशः अग्नेनाशय सन्दृशः ईर्ष्यासूये बुभुक्षाम् ईर्ष्यासूये बुभुक्षाम् ईर्ष्यासूये बुभुक्षाम् ईर्ष्यासूये बुभुक्षाम् ईर्ष्यासूये बुभुक्षाम् मन्युं कृत्वाञ्चरीधिरे मन्युं कृत्वाञ्चरीधिरे मन्युं कृत्वाञ्चरीधिरे मन्युं कृत्वाञ्चरीधिरे मन्युं कृत्वाञ्चरीधिरे रथेन किगुं शुकावता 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 अग्नेनाशय सन्तृशः अग्नेनाशय सन्तृशः अग्नेनाशय सन्तृशः अग्नेनाशय सन्तृशः अग्नेनाशय सन्तृशः